अपामार्ग तंडुलीय अध्याय। तान्युपस्थितदोषाणां स्नेहस्वेदोपपादनैः पंचकर्माणि कुर्वीत मात्राकालौ विचारयन्। मात्राकालाश्रया युक्तिः सिद्धिर्युक्तौ प्रतिष्ठिता तिष्ठत्युपरि युक्तिज्ञो द्रव्यज्ञानवतां सदा। स्मृतिमान् हेतुयुक्तिज्ञो जितात्मा प्रतिपत्तिमान् भिषगौषधसंयोगैश्चिकित्सां कर्तुमर्हति। षड्विरेचन शताश्रती अध्याय। षड् विरेचनाश्रया इति क्षीर मूल त्वक् पत्र पुष्प फलानीति। पंचकषाययोनय इति मधुरकषायो अम्लकषायः कटुकषायस्तिक्तकषायः कषायकषायश्चेति तंत्रे संज्ञा। पंचविधं कषायकल्पनमिति तद्यथा स्वरसः कल्कः श्रुतः शीतः फाण्टः कषाय इति। यंत्रनिष्पीडिताद् द्रव्यात् रसः स्वरस उच्यते। यः पिण्डो रसपिष्टानां सकल्कः परिकीर्तितः। वह्नौ तु कथितं द्रव्यं श्रुतमाहुश्चिकित्सकः। द्रव्यादापोत्थितात् तोये प्रतप्ते निश्यसंस्थितात् कषायो यो अभिनिर्याति स शीतः समुदाहृतः। क्षिप्त्वोष्णतोये मृदितं तत्फाण्टं परिकीर्तितं।